हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्वजा चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् कामश्वम् पुरुषानः अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनी श्रियम् देवीमुपह्वये श्रीर्मा देवीर्जुषताम् कान्तोऽस्मिताम् हिरण्यप्राकारामाद्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ति पद्मे स्थिताम् पद्मवर्णाम् त्वामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसाज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मेनस्य ताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमद्यम् ददातु मे क्षुत्पिपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमदवृद्धिम् च सर्वाण्यर्नद मे गृहात् गन्धद्वारान्दुराधरणाम् नित्यपुष्टाम् गरीषिणीम् ईश्वरीकम् सर्वभूतानाम् त्वामिहोपह्वये श्रियम् मनसः काममाकोतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य मयिश्रीष्टयतायशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आवस्रजन्तस्निग्धानि जिग्मीतवस मे गृहे निजदेवीम् मातरम् श्रियम् वासय मे कुले आर्द्रायकर्णीम् यष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रबोधम् गावो दास्योऽश्वान् विन्देयम् पुरुषाणः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मम् मयि सन्निधत्स्व श्रियै जातश्रिय आनिर्याय श्रियम् वयोजऋतुभ्यो दधातु श्रियम् वसाना अमृतत्वमायन् भवन्ति सद्यः समितामिदद्यो श्रिय एवैनम् दच्छ्रिया वा दधाति सन्ददमृजावषकृत्यम् सन्दत्तम् सन्दीयते प्रजया पशुभिः य एवम् वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्।
प्रचोदयात्